गीते हरिय कमल विहारिणि हरिय कमल विहारिणि सुंदर सुपुनीते ओम जय भगवत गीते समत त्याग शिखावनी हरिमुख जीवानी हरिमुख जीवानी सकल शास्त्र की स्वामिनी सकल शास्त्र की स्वामिनी श्रुतियों की रानी ओम जय भगवत गीते ओम जय भगवत गीते मैया जय भगवत गीते हरिय कमल विहारिणि हरिय कमल विहारिणि सुंदर सुपुनीते ओम जय भगवत गीते ओम जय भगवत गीते मैया जय भगवत गीते हरिय कमल विहारिणि हरिय कमल विहारिणि ओम जय भगवत गीते। हरे कृष्णा। हरि बोल माताजी, हरि बोल। Hare Krishna. So now we will go to Gita Mahatmya followed by Mangalacharan. Gita Shastramidam Punyam Yah Padet Prayatapuman Vishnu Padavamapnoti Bhayashokavivarjita. One who with a regulated mind recites with devotion this Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikunta, the residence of Lord Vishnu, which is always free from the mundane qualities based on fear and lamentations. Gītātyāyana shīlasya pranayama parasya cha naiva shantihi papani purva janma kritani cha. Mataji, you can make the screen bigger. Big. Full screen might be. If one read Bhagavad Gita very sincerely with all seriousness, then by the grace of the Lord, the reaction of his past misdeeds will not act upon him. Maline mojanam pumsam jalasnanam dine dine sakrit Gitamrita snanam samsara malanashanam. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita sukita kartavyam kimane shastra vistare ya swayam padmanabhasya mukha padma vinisrita. Because Bhagavad Gita is spoken by the Supreme Personality Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it's not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it's the essence of all Vedic literatures, especially because it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasham vishvam Vishnu Vaktrad Vinisritam Gita Gandogatam Pitva Punarjanmana Vidyate. By drinking the Ganges water of Gita, the divine quintessence of Mahabharata emanating from the holy lotus mouth of Lord Krishna, one will never take rebirth in the material world again. In other words, by devotionally reciting Gita, the cycle of birth and death is terminated. Sarvopanishado Gao Gotha Gopalanandana Partho Vatsa Sudhir Bhokta Duktam Gitamritam Mahat. All the Upanishads are like a cow, and the milker of the cow is Lord Krishna, the son of Nanda. Arjuna is the calf, the beautiful nectar of the Gita is the milk, and the fortunate devotees of fine theistic intellect are the drinkers and enjoyers of that milk. Ekam Shastram Devaki Putra Gitam
एको देवो देवकी पुत्र एव एको मन्तस्तस्य नामानि यानि कर्माभिगन्तस्य देवस्य सेवा. There need be only one holy scripture, the divine Gita, sung by Lord Sri Krishna. Only one worshipable Lord, Sri Krishna. Only one mantra, his holy name, and only one devotional service to the supreme worshipable Lord Sri Krishna. Hare Krishna. Swati Mataji can start with Mangalacharan. Hare Krishna Mataji. Om Ajnanatimirandhasya Jnananjana Shalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupa Kadamayam Dadati Swapadantikam. Vandeham Sri Guru श्रीयुतपदकमलं श्रीगुरुं वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च. हे कृष्ण करुणा सिंधु दीनबंधो जगतपते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिसी वेदांत स्वामिनीति नामिने नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्णा हरे हरे श्री राधे श्री राधे. Hare Krishna. Thank you, Mataji. So we'll start with chapter 1. Gauri Sham Prabhuji, Hare Krishna. Can you please unmute? So now Mr. Prabhu's father will start with chapter 1 recitation now. Hare Krishna Prabhu. You can unmute yourself, your co-host Prabhu. Mataji, your screen is very, like, can you enlarge it? No, to the side button. There is maybe zoom. It's not full screen. No, it's not showing full screen to me. Above there is a maximize button, no? Hare Krishna, can you hear me? Hare Krishna Prabhu, yes Prabhu. You can start Prabhu. अथ श्रीमद् भगवद गीता अर्जुन विषाद योगो नाम प्रथमो अध्यायः. धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे संवेदायुयुत्सवः मामका पाण्डवाश्चैव किम् अकुर्वत संजय. संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनः तदा आचार्यम् उपसंगम्य
राजा वचनम अब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्य महतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीम अर्जुन समायुधि युयुधानो विराटश्च द्रुपदः च महारथः धृष्टकेतुः चेकितानः काशीराजः च वीर्यवान् पुरोजित कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युः च विक्रान्त उत्तमौजाः च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि मे भवान् भीष्मः च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामा विकर्णश्च सोमदत्तिः तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्म अभिरक्षितं पर्याप्तं तु इदम् एतेषां बलं भीम अभिरक्षितम् अयनेषु च सर्वेषु यथा भागम् अवस्थिता भीमम् एव अभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्य उच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खः च भैर्यश्च प्रणव आनक गोमुखा सहसा एव अभ्ययन्त सशब्द तुमुलो अभवत् ततः श्वेत हयैः युक्ते महति सन्दने स्थितौ माधवः पाण्डवः चैव दिव्यौ शङ्खौ प्रमुदमुः पाञ्चजन्यं हृषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा प्रकोदयः अनंत विजयं राजा कुंती पुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वास शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्विकिः च अपराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारय नमश्च पृथिवीं चैव तुमुलो अभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुः युध्यमाण्डवः ऋषिकेशं तथा वाक्यम् इदम् आह महीपते अर्जुना उवाच सेनयो उभयोर्मध्ये रथं स्थापय मे अच्युत यावत् एतान् निरीक्षेऽहं योद्धकामान् अवस्थितान् कैः मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानाम् एव अक्षेऽहं य एते अत्र समागता धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवम् उक्तो हृषिकेशो गुडाकेशेन भारत सेनयोः उभयोर्मध्ये स्थापयित्वा रथोत्तमम्
भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् संवेतान् कुरून् इति। तत्र अपश्यत् स्थितान् पार्थः पितॄन् अथ पितामहान् आचार्यान् मतुलान् भ्रात्रान् पुत्रान् पौत्रान् सखीन् तथा श्वशुरान् सुहृदश्चैव सेनयोः उभयोः अपि तान् समीक्ष्य च कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया पर्याविष्टो विषेदन् विषेदन् इदम् अब्रवीत्। अर्जुनोवाच दृष्ट्वा इमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुः च शरीरे मे रोमहर्षण च जायते गाण्डीवं संस्कृते हत्वा त्वक् च एव परिदह्यते न च शक्नोमि अवस्थातुं भ्रमति इव च मे मनः निमित्तानि च पश्यामि विरीतानि विरीति विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजनम् आहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैः जीवितेन वा येषाम् अर्थे कांक्षितं नो राज्यं भोगा सुखानि च त इमे अवस्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्याला संबंधिनः तथा एतान् न हन्तुम् इच्छामि घ्नतो अपि मधुसूदन अपि त्रैलोक्यराजस्य हेतोः किं नो मही कृते निहत्य धार्तराष्ट्रान् राष्ट्रान् नः का प्रीतिः स्यात् जनार्दन माम् एव आश्रयेदस्मान् हत्वैतान् आतितायिनः तस्मान् अर्हा वयं हन्तुं धार्तरान् सबन्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधवः यदि यदि अपि एते न पश्यन्ति लोभ उपहतं चेतसः कुलक्षय कृतं दोषं मित्रदोहे च पातकम् कथं न ज्ञेयम् अस्माभिः पापात् अस्माद् निवर्तितुम् कुलक्षयं कृतं दोषं प्रपश्यत् भिः जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मे नष्टे कुलं कृष्णम् अधर्मो अभवति उत अधर्मभिः भवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वासनेय जायते वर्णसंकरः संकरो नरकायैव कुलग्नां कुलस्य च पतन्तिं पितरो हि येषां लुप्तपिण्डोदकक्रिया दोषः एते कुलग्नानां वर्णसंकरकारकै उत्साद्य अन्ते जाति धर्मा कुल धर्मा च शाश्वता उत्सन्न कुल धर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति इति अनुशोषम् अहो बत महापापं कर्तुं व्यवसिता वयं यत् राज्य सुखो लोभेन हन्तुं स्वजनम् उद्यता यदि मां प्रतीकाराम् शस्त्रं शास्त्रपाणयः धास्त्रास्तारणे हन्त्युः तन्मे क्षेमतरं भवेत् संजय उवाच
एवं उक्त्वा अर्जुनः शङ्खे रथोपस्थ उपाविशत् प्रसृज्य शशरं चापं शोक संविघ्नमानसः। ओम तत्सत् इति श्रीभगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे अर्जुन विषाद योगो नाम प्रथमो अध्यायः। Hare Krishna Prabhu, thank you. We'll unmute everyone. Please chant the Hare Krishna Mahamantra once. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna. So chapter 2. Ataji, please share the screen. द्वितीयोऽध्यायः साङ्ख्ययोग सञ्जय उवाच तं तथा कृपयाविष्णं वज्रपूर्णकुलेक्षणं विषिदन्तमिदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कश्मलम् इदं शमे समपस्थितम् अनागतदृष्टं स्वर्ग्यम् अकिरीटीकरमर्जुन। क्लैब्यामात्मकमापार्थ नैतत्तोपद्यते क्षुद्रं हृद्यदर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीषम् अहं सङ्ख्ये द्रोणं च मधुसूदन। इषुभिः प्रतिहस्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावा श्रेयो भोक्तुम् अभीक्ष्यपीह लोके। हत्वा कामस्तु गुरोन् तीर्त्वा भुञ्जीय भोगं हृदय प्रतिष्ठान्। न चेत् यद्वा जायेम यदीवा न जयेयो यन्नेव हत्वा न जिजीषुवंशा स्थिते प्रमुखे राष्ट्रे। ब्रूहि तन्मे शिष्यस्य तां शाधिमां तां प्रपन्ना। न हि प्रपश्यामि ममापुनाद्याचोशनमिद्रियमाणम् आवाप्य भूमापसप्नम समुद्रं राज्यं सुराणामभिचाधिपत्यम्। संजय उवाच एवं मुक्त्वा ऋषिकेशः गुडाकेश परन्तप नायोऽस्यमिति गोविन्दं त्वा तुष्टिं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषिदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादं च भाषसे गताशो मगतासुं च नानुशोचितं पंडितः। नात्येवं हम जातिनाशं न त्वं नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयं मतः परम्। कदः आगमापायिनो नित्यास्तामस्तितिक्षव भारत यं हीना व्यदयन्ते ते पुरुषं पुरुषर्षभ समाधुक्ख सुखं धीरं सोमावृतत्वय कल्पते न सदो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्त्वा स्मृणोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं तथम् विनाशामव्यस्यास्य न कश्चित् कर्मर्हसि
अन्तवन्ता इमे देहे नित्यो शक्ता शरीरिणः अनासीनो प्रमेयस्य तस्माद्युद्धिष्व भारत यम् एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते व कदाचिन् नायं भूत्वा भविता व न भूयः अजो नित्यं शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ध्यायेनामजमव्ययम् कथं सा पुरुषा पार्थायं घातायति हन्तिकं वांशा जीर्णानि यथा विहाय नवानि गृह्णानि नरोपराणि तथा शरीराणि जीर्णानि नन्यानि संयाति नवानि देहे नैनं चन्धन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छिद्योऽयम् अध्यायोऽहम् अक्लेद्यो शोषयेव च नित्यसर्वागतस्थानो सनातन अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्माद्देवं विधितैनं नानुशोचितुमर्हसि अथा चैनं नित्यजातं नित्यं वा मन्यसे स्मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यो ध्रुवं जन्मामृतस्य च तस्मादपरिहार्यार्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनन्येव तत्र का परिदेवना आश्चर्यवत् पश्यत् कश्चिदेनम् आश्चर्यवत् पश्यत् तथैव चान्यः आश्चर्यवत् चैनं शृणोति तत्त्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्यं न विकम्पितुमर्हसि धर्माधियच्छेयो नत्यस्त्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारामुपाहतं सुखिना क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथा चित्तम् इमं धर्म्यं संग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि सम्भवातिश्च कीर्तिम् अकीर्तिं चरणादिच्यते भयाद्रणा दुःपरतरं मप्स्यन्ते महारथः येषां च त्वं बहुमतो भूत्वा यस्यासि लाघवम् आवाच्य वादंशा बहो नादिश्यन्ति तवाहितः निन्दन्तस्व सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा मोक्षसे महिम् तस्माद्युद्दिष्ट कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभालाभौ जयाजयम् ततो युद्धाय युज्यस्व नैनं पापमवाप्स्यसि एषा ते विहिता संख्ये युधिर्योगे विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मं बन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति तत्रयायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो बलात् स्वयमसायात्मिका बुद्धि कुरुनन्दना बहुशाखाह्यनं तश्च बुद्ध्यो अव्यवसायिनम् यामिमां पुस्तितां वाचं प्रवदन्ते विपश्चितः वेदवादरतः पार्था नानैस्तिवादिनः कामात्म
आत्मन स्वर्गपरा जन्म कर्मा फलप्रदां क्रिया विशेषा बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्य प्रसक्तानां तया कृतचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्या विषया वेदा निस्त्रैगुण्य भवार्जुन निर्द्वन्द्वा नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावनार्था उदापाने सर्वतः सम्प्रदोदके तवन्तर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्ते सङ्गोऽस्त्वकर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त धनञ्जय सिद्ध्यो सिद्ध्युः समभूत्वा समत्वं योग उच्यते दूरेण व्यवहारं कर्म बुद्धियोगद्धनञ्जय बुद्धौ शरं मन्यच्च कृपाणः फलहेतवा बुद्धियुक्तो जहातिह उभे सुकृता दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मस्तु कौशलम् कर्मजं बुद्धियुक्तो हि फलं त्यक्त्वा मनीषिणः जन्मबन्धा विनिर्मुक्तः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्वातिति रश्यति तदा गन्तस्य निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नते यदा स्वस्थस्य निश्चला समाधावचला बुद्धिस्तदा योगमावाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किमसीता वदेत किम् श्रीभगवानुवाच प्रजाहाति यदा कामन् स्वर्णावर्तमनोगतान् आत्मनैवात्मना तुष्टः स्थितप्रज्ञस्तोचते दुःखेष्वानोद्विग्नमानः सुखेषु विगता स्पृहा वीतरागा भयाक्रोधः स्थितधिर्मुनिरुच्यते यः सर्वत्रानविस्मेहस्ततत्राप्त्याशुभाशुभम् नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मुन्नो अग्निनिवासः इंद्रियाणि इंद्रियार्थभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निहारस्य देहिनः रसवर्जं रोषाप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इंद्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्सरः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयन्तुं सः संगस्तेषु जायते संगस्तं जायते कामः कामत्रोक्तो अभिजायते क्रोधद्भवति सम्मोहः सम्मोहात्मापि विभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषा विमुक्तेस्तु विषयेन्द्रियश्चरन् आत्मवैश्वर्यविधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरोऽस्योपजायते प्रसन्नचेतसो ह्यशो बुद्धिपर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभवयतः शान्तिरन्तस्य कुतः सुखम् इन्द्रियाणां हि चरतं यन्मनो अनुविधेयते तदस्य हरति प्रज्ञां वायुर्नामिव हंसति तस्यात्मदस्य महाबाहो निगृहीतानि सर्वशः इंद्रियाणि इंद्रियार्था हस्तभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्य जाग्राति भूतानि सनाशी पश्यतो मुनेः अपूर्यमाणमचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत्पाकं यं प्रविशन्ति सर्वे सा शान्तिमाप्नोति न कामि कामि विहाय कामन्यः सर्वन्नोपं शरति निःस्पृहा निर्ममो निरहङ्कारः सा शान्तिमधिगच्छति एषा ब्रह्मी स्थितिः पार्थ नैनं प्राप्य विमुह्यति
स्थितौ स्यामन्तकाले अपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। The chapter 3 for Tamil department. Danya Dharmeshri Mataji. Hare Krishna. Mataji, I humbly request other devotees, Mangalamai Mataji, Vadikarsi Mataji, and Eknamsa Mataji to raise your hands. Okay, Hare Krishna. Other three, Mataji, your screen is not clear actually. It's okay. Krishna Mataji. Hare Krishna. Little down. Yeah. Atha triyodhyayah Arjuna uvacha Jaya shechet karmanaste mata buddhir janardana tat kim karmani gore mam niyojaya shekeshava vyashmishreneva vyakena buddhi mohasya ye shivame tad ekam pada nischitya yena shreyavaham apnuyam. Shri Bhagavan uvacha लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघा ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनं न कर्माणम् अनारम्भं नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यासनाय एव सिद्धिं समाधिगच्छति न हि कश्चित् क्षणम् अपि जातु तिष्ठति अकर्मकृत् कार्यते ये अवश्य कर्मा सर्वा प्रकृति जैगुणैः कर्मेन्द्रियाणि संयम्य स्यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः उच्यते यस्तेन्द्रियाणि मनसा नियमायार्भते अर्जुन कर्मेन्द्रियाणि कर्मयोगम् अशक्तसा विशिष्यते नियतं कुरु कर्म त्वं कर्मज्यायो है अकर्मणः शरीरायात्रापि चाते ना प्रसिद्ध्येत् अकर्मणः यज्ञात् कर्मणो अन्यत्र लोको अयं कर्म बन्धनाः तत् अर्थं कर्म कौन्तेय मुक्त संग समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रशविष्याध्वं येषव्यो अस्विष्टकामधुक्. Yes, Mangalam Mataji, please. Once again, Mataji. I will unmute 1 second. Yes. Please, Mataji. देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः दैदत्ता न प्रदायभ्यो यो भुङ्गदेस्तेन एव सः यज्ञजिष्टासि नग सन्तो मुच्यन्ते सर्वकिल्बिषैः पुञ्जते ते त्वकं पापा एव सन्ध्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्न सम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुबद्धय दीहयः अगायुरीन्द्रिया रामो मोघं पार्थ स जीवति यस्त्वात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव स सन्तुष्टः तस्य कार्य न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन्द् न चास्य सर्वभूतेषु कश्चिदर्थ व्यभास्करः तस्मात् सक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः
कर्मणैव हि संसिद्धिम् आस्थिता सनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यत् आचरति श्रेष्ठस्तत्तत्येवेदरो जनः स यत् प्रमाणं कुरुते लोकस्तत् अनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्य अतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वसः उत्सिदेयुरिमे लोका न कुर्यां कर्म चेत्तहं सङ्ग्रस्य च कर्ता स्याम् उपहन्याम् इमा प्रजाः सक्तकर्मण्य अविद्वांसो यदा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः सिखेषु लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारावमूढात्मा कर्ताहम् इति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तन कृत्स्नविदो मन्दान् कृत्स्नाविन्न विज्यते मयि सर्वाणि कर्माणि सन्न्यस्य ध्याश्चेतसः निर्ममो भूत्वा युदास्यस्व विगत जीवरः. Thank you. 1 second. Ekanaam Mataji, please unmute yourself. ये मे मदम् इदं नित्यम् अनुष्ठन्ति मानवाः शरद्बन्ध अनशयन्तो मुच्यन्ते ते अभिकर्मभिः ये त्वेत् अप्यसुन्दो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् वित्ति नष्टान् असेदसः शत्रुसंश्रेष्ठते स्वस्य प्रकृते ज्ञानवान् अपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्य इन्द्रिये सर्ते रागद्वेषौ व्यवस्थितौ तयो न वशम् आगच्छेत् दौहस्य परिपन्थिनौ श्रेया स्वधर्मो विगुणा परधर्मात् स्नष्टिदात् स्वधर्मो निधनं श्रेया परधर्मो भयावहः अर्जुन उवाच अदकेने प्रयुक्तो अयं पापं सरति पुरुषः अनिच्छन्नपि वाष्णेय बलात् इव नियोजितः श्रीभगवान् उवाच काम एष क्रोध एष रजगुणसमुद्भवः महाक्षणो महापाप्मा नित्येनं इह वैरिणम् धूमेन आव्रियते वह्निर्यदादर्शो मलेन च यदो उल्पो नावृतो गर्भस्तदा तेन ते आवृतं ज्ञानं येदेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्प्रेण प्रणो नालेन च इन्द्रियाणि मनोबुद्धिर् अष्ट्याधिष्ठानम् उच्यते येदर्विमोहयत् एष ज्ञानम् आवृत्य देहिनम् यत्तीर्थबुद्धि सलिले न कर्चित् नेशस्वविज्ञेषु स एव कोक्करः तस्मात् त्वम् इन्द्रियाणि यद्दौ यं परदर्शभः पाप्मानं प्रजहीयेणम् ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुर् इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर् ये बुद्धे परदस्तुषः एवं बुद्धे परं बुद्ध्वा संस्तप् आत्माना जगि शत्रुदं महाबाहो कामरूपं तु प्रासादम् ओम तत् तत् तत्सदिति प्रभु माताजी
Yes, Om Tatsavidi Srimad Bhagavad Gita. ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे कृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्णा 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 हरे कृष्णा हरे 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 राम हरे राम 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 हरे हरे राम राम हरे कृष्णा तेलुगु डिपार्टमेंट हरे कृष्ण माताजी वंदिता तुंग विद्या माताजी चंद्रकांत प्रभु जी चंद्रावती माताजी प्लीज हैंड राइज अथ चतुर्थोऽध्यायः श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप एवं स एवायं मया तेत्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तदैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागसः तस्य कर्तारमपि मां विद्यत्कर्तारमव्ययम् न मां कर्मणि लिम्फन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि ज्ञात्वा मोक्षसे अशुभात् कर्मण्यो ह्यपि बोद्धव्यं बोद्धव्य च व्यञ्च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मयः पश्ये न कर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मस्कृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्ने दग्धकर्माणां तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्त्वा निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः
यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु शब्दादीन् विषयान्यन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञ योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संस्थितौ रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताः हराः प्राणेषु जुह्वति सर्वेभ्येते यज्ञविदो यज्ञष्टपथकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्तो यज्ञस्य कृतोऽन्यः कुरु सत्तमा। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि परप्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषानि द्रक्ष्यस्यात्मन्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव रुजिनं सन्तरिष्यसि यतैधांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृस्तं ज्ञानासीनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास योगो नाम तृतीयोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम हरे राम राम हरे हरे। हरे कृष्णा चैप्टर 5 गुजराती डिपार्टमेंट। हरे कृष्णा प्रभु। हरे कृष्ण। अथ पंचमोऽध्यायः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यास कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेय स नित्य सन्न्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्य योगो पृथक् बाला प्रवदन्ति न पंडिताः एकमप्यास्थितः सम्यग् भयोर्विदन्ते फलम्। यत्सांख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते।
एकं सांख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुमगयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन् अपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये युक्तकर्म फलं त्यक्त्वा शान्तिम् आप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा संन्यासस्ते सुखं वशी नवद्वारे पुरे देहि नैवं कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तज्ज्ञानं येषां नासीत् आत्मनः तेषाम् आदित्यवत् ज्ञानं प्रकाशयति तत्परम् तद्बुद्धया तद् आत्मानः तत्निष्ठा तत्परायणः गच्छन्त्य अपुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः इहेतेर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् हरे कृष्णा। न प्रहस्येति प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियम् स्थिरबुद्धिर्सम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः दीपेश्वरी माता जी। हरे कृष्ण। बाह्यस्पर्शेषु अशक्तात्मा विन्दति आत्मनि यत् सुखं स ब्रह्म योगयुक्तात्मा सुखम् अक्षयम् अश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुख अनन्तराराम तथान्तज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषा छिन्नद्वेधायतात्मानः सर्वभूतहिते रताः कामक्रोधो विमुक्तानां यतीनां यत् चेतसाम् अभीतो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणाप्राणो समो कृत्वा नास्याभ्यन्तरचारिणो
यतेन्द्रियमनोबुद्धिर्मुनिमोक्षपरायणः विगतेच्छाभयक्रोधः यशदा मुक्त एव च भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्याय। श्रीकृष्ण हरे कृष्ण हरे हरे कृष्ण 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 हरे कृष्ण राम हरे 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 राम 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 कृष्णा। हरे कृष्ण हरे कृष्णा विजय कुमारी माता जी प्लीज अनम्यूट योरसेल्फ Yes, Mataji. Can I start now, Mataji? yes Om Shri Guru Pyo Namaha. Om Shri Krishna Paramatmane Namaha. Ada Srimad Bhagavad Gita. Ada Sashtothyayaka. Dana Yogo Namaha. Shri Bhagavan Uvacha. Anasridat Karma Palam. Karyam Karma Karoti Yaka. Sasanna Yasi Cha Yogi Cha. Nani Raksena Chakriyaka. Yam Sanna Yasam Idi Prahur. Yogam Tantam Vitti Pantava. Nakya Sanna Yasta Sangalpo. Yogi Bhavati Kaschana. Aru Rukshor Muner Yogam. Karma Karana Muchyate. Yoga Rudasya Dasyaiva. Samakharana Muchyate. यदा हीनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उत्तरेत् आत्मनात्मानं नात्मानम् अवसादयेत् आत्मनो बन्धुर् आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुस्ते वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोगो ज्ञान विज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुकृन्मित्रात्युदासीन मध्यस्थत्वेष्य बन्धुषु तदुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रगसी स्थितः एकाकी यदचित्तात्मा निराशीर् अपरिग्रहः। हरे नमताजी शिशौ देश प्रतिष्ठाप्य स्थिरम् आसनमात्मनः नात्य उच्चरितं नादिनीशं शैलाजिनकुशोस्तरं तात्रैकाग्रं मनः कृत्वा यश्चित्तेन्द्रियक्रियः उभाविश्याचेन युञ्ज्यात् योगम् आत्मविशक्तये संयमं कायशिरोग्रीवं तारयन् असलं स्थिरः सम्प्रक्रेक्षो नासिकाग्रं स्वं दिशश्च नवलोयगयान् प्रशान्तात्मा विहदभिर्ब्रह्मचारि व्रते स्थितः मनसंयम्य मच्चित्तो युक्त आसीदमत्परः युज्यन्न एवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमा मत्संसमधिगच्छति नात्यस्नदस्तु योगिस्ति न चैकान्तमनस्नदः न चादिस्वप्नशीलस्य जाग्रतो नैव अर्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु
युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवाधिष्ठते निःस्पृहा सर्वकामेभ्यो युक्त इत्युच्यते तदा यदा तिबो निवादस्थो देग्नदेशोपमा स्मृता योगिनो यदसिद्धस्य युञ्जतो योगमात्मनः यत्रो परमदे चित्तं निरुद्धं योगसेवया यत्र सैवात्मनात्मानं पश्यन्नात्मनि तुष्यति. Hare Krishna Mataji. Radha Mataji, please unmute yourself. Radha Jagannathan Mataji. Hare Krishna. Hare Krishna Mataji, please unmute yourself. Sivagami Mataji, you only continue Mataji. Mataji is not unmuting. Hare Krishna. Hare Krishna Mataji. Yeah, you only continue. Yeah. Okay Mataji. Hare Krishna Mataji. படிச்சிட்டு Mataji, sorry, unmute பண்ண விட்டுட்டேன். Okay, fine. You continue then. Continue. Okay, Mataji. Yeah. Yes, yam labdva chaparam labham. Yam labdva chaparam labham manyatena tata yasmin sthito na dukkhena kurunapi vichalyate tam विद्यात् दुःख संयोग वियोगं योग संहितं स निश्चयेन योक्तव्यो योगो अनिर्विण्ण चेतसा संकल्प प्रभवान् कामां त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रिय ग्रामं विनियम्य समन्ततः शनैरुपमेद् बुद्ध्या धृति गृहीतया आत्मसंस्थं मनस्कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतात् मन्येव आत्मन्येव वशं नयेत् प्रशान्तमनसं हीनं योगिनं सुगमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषं युज्ञन्नेवं सदा आत्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पृशद्मध्यन्त सुखमश्नुते सर्वभूतात्मनामानं चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति. हरे कृष्ण माताजी. Thank you. Tilagati Mataji, please unmute. हरे कृष्ण माताजी. Hare. सर्वभूतस्थितं यो मां भजते एकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते. आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः. अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितं स्थिराम्. चञ्चलं हि मनः कृष्ण प्रमाति बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्. श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते. असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुम् उपायतः. अर्जुन उवाच अयति श्रद्धयोपेतो योगाचलितमानसः अप्राप्य योगसंसिद्धिं कां गतं कृष्ण गच्छति. कच्छिन्नोपविभ्रष्टश्चिन्नाभ्रम् इव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पति.
एतन्मे संशयं कृष्ण चेतुम् अर्हस्य शेषतः त्वदन्यसंशयस्यास्य चेता न ह्युपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तादगच्छति। हरे कृष्ण माताजी। हरे कृष्ण माता तारणी माताजी प्लीज आगे। प्राप्य पुण्यकृतां लोकान् उषिद्वा शाश्वती समाः शुशीनां श्रीमतां केहे यो ह भ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतत्ति दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते देहिकं यत ते च ततो भूय संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते अवशोभिषः जिज्ञासुरपि योगस्य शब्दब्रह्मादिवर्तते प्रयत्नात् यतमानस्तु योगी संसिद्धकिल्पिषैः अनेह जन्म संसिद्धस्ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽभिमदोदितः कर्मिभ्यश्चाधियोगो योगी तस्मात् योगी भवार्जुन योगिनाम् अपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धवान् भजते यो मां समे युक्ततमो मतः। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरे कृष्णा हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम राम राम। कन्नड डिपार्ट्मेंट। हरे कृष्ण। हरे कृष्ण अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायु मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरस्तथा अपरेयम् इतः त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो यद्येदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणि उपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यः किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजस्काश्मि भवद्विधावसौ जीवनं सर्वभूतेषु तपस्यास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थः सनातनम् धीर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। हरे कृष्ण। बलं बलवतं चाहं कामरागविवर्जितं धर्मविरोधो भूतेषु कामोऽस्मि भरतवर्षभ ये चैव सात्विका भावा राजस्तमश्च स ये मत एव तन्विद्धि नातां तेषु ते मयि त्रिभिर्गुणमयैर्भावयेदि सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परं व्ययम् दैवी हैषा गुणामयी मम माया दुरत्यया मामेवा ये प्रपद्यन्ते मायामेतं तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमः मायाया पृहता ज्ञाना सासुरं भावमाश्रिता
शतर्विधा भजन्ते मां जनः सुकृतनो अर्जुन आर्तो जिज्ञासु सुरार्ताति ज्ञानी च भरतवृषभ तेषां ज्ञानी नित्या युक्ताः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनो अर्थार्थम् अहं सा च मम प्रिया उदार सर्व एवैते ज्ञानितात्मय मे मतम् अस्तिता सहि मुक्तात्मा मामेवनुत्तमं गतिं बहुनां जन्मनामान्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति सहमात्मा सुदुर्लभा कामैस्तैस्तैर्प्रदाज्ञान प्रपद्यन्ते अन्यदेवता तन्तं नियमस्ताय प्रकृत्या नियथा स्वया. हरे कृष्णा. परम मंगल माताजी. हरे कृष्णा. परम मंगल माताजी. हरे कृष्णा. परम मंगल माताजी अनम्यूट ಮಾಡಿ. ಮಾಡಿ ಮಾತಾಜಿ. ಅನ್ಮ್ಯೂಟ್ ಆಗ್ತಾ ಇರಲಿಲ್ಲ ಮಾತಾಜಿ, ಸಾರಿ. यो यो म्यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य चलं श्रद्धां तामेव विददाम्यहं सतया श्रद्धया युक्ताः तस्याराधनामीयते लभते च ततः कामान् मह्येवाविवितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति ममापि अव्यक्तं व्यक्तिमापनं मन्यते मम बुद्धयः परं भावमजानन्तो मम व्ययम् अनुत्तमं नाहं प्रकाशः सर्वस्य योगो माया समावृतः मूढोऽयं नाभिजानाति लोको ममजम् अव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परं तपा येषां त्वन्तगतं पापं जननां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढरताः जरामरणमोक्षाय ममाश्रित्य यतन्ति हे ते ब्रह्म तद्विदु कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकाले पचामां ते विदुयुक्तचेतसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे हरे कृष्ण हरे कृष्णा हरे हरे कृष्णा कृष्णा कृष्ण कृष्ण हरे कृष्णा हरे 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 राम हरे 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 राम हरे राम हरे राम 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 हरे राम हरे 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 राम. मणिमंगलम. हरे कृष्ण. हरे कृष्णा. अनुराधा माता जी और राखी माता जी, आप अपने हैंड दोनों रेज कर लीजिए. हरे कृष्णा. ओम श्री परमात्मने नमः. अथ अष्टम अध्याय. अर्जुन उवाच किं तद्ब्रह्म किम् अध्यात्मं किं कर्म पुरुषोत्तमा अधिभूतं च किं प्रोक्तम् आदिदेवं किमुच्यते अधियज्ञ कथं कोऽत्र देहेऽस्मिन् मधुसूदना प्रयाणकाले च कथमा ज्ञेयोऽसि नियतात्मभिः. श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावो अध्यात्मम् उच्यते भूतभावोद्भवकरः विसर्गकर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषश्चादिदेवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बरः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति स मद्भावं याति नास्यत्यत्र संशयः.
यं यं वापि स्मरन् भावं त्यज्यत्यन्ते कलेवरं तं तमेवेति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु माम् अनुस्मरयुत्य च मयि अपरितं मनो बुद्धिर्मामे वेश्यसि असंशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अनोरणीयां स्मरेत यः सर्वस्य दातारम् अचिन्त्य रूपम् आदित्यवर्णं तमसा परस्तात् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणम् आवेश्य सम्यक् सतं परं पुरुषमुपेति दिव्यम् हरे कृष्णा अनुराधा माताजी प्लीज अनम्यूट माताजी यदक्षरं वेदविदो वदन्ति विशन्ति यत्तयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवच्छे सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्धन्य आध्यात्मन प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहर्माम अनुस्मरन् यः प्रयाति त्यजन्देहं स याति परमां गतिम् अनन्यचेता सततं यो मा स्मृति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धि परमां गताः आब्रह्मभुवनलोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद् ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं ते होरात्रविदो जनः अव्यक्तादव्यक्त्य सर्वा प्रभवन्त्य अहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसङ्गके भूतग्राम स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। हरे कृष्ण। अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्था परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र कालेस्त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति यं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्ल षण्मासा उत्तरायण तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमे रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनम् यत्र चान्द्रमसं ज्योतिर्योगिर्प्राप्य निवर्तते शुक्लकृष्णे गतिर्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मन्यन्ति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वैदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परमस्थानमुपैति चाद्यम्
ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। हरे हरे कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे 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 राम हरे राम हरे राम कृष्ण हरे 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 राम राम हरे राम कृष्ण हरे हरे राम हरे हरे राम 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 हरे हरे हरे। हरे Chapter 9 Marathi Department. Hare Krishna. हरे हरे कृष्ण अमृता माता जी। हरे कृष्ण। यस ॐ प्लीज श्री स्टार्ट। परमात्मने नमः। नमः राजविद्या श्रीमद्भगवद्गीता राजगुह्ययोगो योगो नाम नाम अथ नवमोऽध्यायः। नवमोऽध्यायः। ॐ श्रीभगवानुवाच इदं तु ते गुह्यतमं गुह्यतमं प्रवक्ष्याम्यनसूयवे प्रभाष्यामनसूयवे ज्ञानं ज्ञानं Hare Krishna Amrita Mataji, can you unmute once more? Hare Krishna. हरे कृष्ण। हरे कृष्ण माता जी। हरे कृष्ण। ॐ श्री Two voices, परमात्मने two voices are coming. There's only one person, no, chanting Amrita Mataji. हरे कृष्ण माताजी। यस मैम। Pooja Mataji, just mute yourself. Yes, Amrita Mataji can continue. यस हरे कृष्ण। ॐ श्री परमात्मने परमात्मने नमः। श्रीमद्भगवद्गीता राजविद्या राजगुह्ययोगो नाम अथ नवमोऽध्यायः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमन् धार्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धदानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबन्धन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु। हरे कृष्णा योजना माता जी। कैन यू रेज योर हैंड? हरे कृष्णा। हरे कृष्ण माताजी। यस यू कैन रीड फ्रॉम 9.10। या माताजी। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्वि परिवर्तते। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम् परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशामोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो ये यततंश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्
सत्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुर्हंयज्ञस्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार रुक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानन्निधामं बीजमव्ययम्। हरे कृष्णा क्षितिजा माताजी प्लीज अनम्यूट योरसेल्फ। हरे कृष्ण। तप्यामहं वहं वर्षं निगृह्णात्म्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाम अर्जुन त्रैविद्यमां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यानदिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्यश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेम वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य अविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु माभिजानन्ति तत्त्वेनातश्च्यवन्ति ते यान्ति देवव्रता देवान् पितृ यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्ति उपरुतम् अश्नामि प्रयतात्मनः यत्करोषि यत् अश्नासि यज्जुहोसि ददासि यत् तपस्यसि कौन्तेय तत्कुरुष्व मद अर्पणम्। हरे कृष्णा शुभाशुभ फलैरेवं मोक्षसे कर्मबन्धनैः संन्यास योगयुक्तात्मा विमुक्तो मामुपैष्यसि सम्मोहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यप्रभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वन् शान्ति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास् तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणः पुण्या भक्ता राजर्षयस्तथा अनित्यं सुखं लोकं निमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजिम्मा नमस्कुरु मामे वैश्यसि युक्तैव मात्मानं मत्परायणः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे हरे कृष्ण हरे 10 तेलुगु डिपार्टमेंट। हरे कृष्ण कृष्ण सेवनी माताजी। हरे कृष्णा। श्रीमद् भगवद गीता चैप्टर 10 अथ दशमोऽध्यायः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वसः।
यो माम् अजम् अनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समत्येषु सर्वपापैः प्रमुच्यते बुद्धे ज्ञानम् असम्मोहः क्षमा सत्यं दमः समः सुखं दुःखं भवो भावो भयं च अभयमेव अहिंसा समता तुष्टिस्तपोदानं यशो यशः भवन्ति भवभूतानां मत्त एव पृथग्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमा प्रजा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः यो अविकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वत अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण ते दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् मां स्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। हरे कृष्ण। श्रीभगवान् उवाच हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरं सुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पति सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमास्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुको प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयस्य पक्षिणां
पवनः पवतामस्मि रामः सहस्रभृतामहं झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामसिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवस्य भविष्यताम् कीर्तिः श्रीर्वाक्सनारीणां स्मृतिर्मेधा धृतिक्षमाः बृहत्साम तथा साम्नां गायत्रे छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामहम् कृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचरम् नास्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तु देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमजूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंससम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन पिष्टभ्याहमिदं कृष्णम् एकांशेन स्थितो जगत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्ण हरे हरे कृष्ण हरे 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 राम कृष्ण हरे राम हरे राम हरे राम हरे राम हरे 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 राम हरे राम राम Chapter 11 Tulu Department. यस माता जी हरे कृष्ण सविता माता जी हरे कृष्ण माता जी हरे कृष्ण। ओम श्री परमात्मने नमः। अथ एकदशोऽध्यायः विश्वरूपयोगो नाम। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसञ्चितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां श्रुत्वा विस्तरशो मया त्वत्तकमलपत्राक्ष माहात्म्यामपि चाव्ययम् एवमेतद्यथार्थ त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया दृष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथसहस्रश नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इह कस्तं जगत्कृस्तं पश्चाद्या सचराचरं मम देहे गुडाकेश यच्चान्यद् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्य ददामि ते चक्षु पश्य मे योगमैश्वर्यम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वर्यम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्यभरणम् दिव्यानेकोद्यतायुधम्
दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकदा अपश्यद्देव देवस्य शरीरे पाण्डवस्तदा तथा सा विस्मयाविष्टो हृष्टरोमा धनञ्जय प्रणम्य शिरसा देवं कृतज्ञालिरभाषत अर्जुन उवाच पश्यामि देवंस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माण्डमीशं कमलासनस्थं ऋषींश्च सर्वानुर्गांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां तुन्निरीक्षं समन्तात् दीप्तानलार्कद्युतपमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्यया शाश्वता धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वदेशसा विश्वमिदं तपन्तम् द्या पृथिवीयोरिदमन्तरं हि व्याप्तं त्वया केन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वं सुरसङ्घ विशन्ति केचिद् भीता प्राञ्चलयो गृह्णन्ति स्वस्तीत्युक्त्या महर्षि सिद्धसङ्घा स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यवसवो ये च साध्या विश्वेश्विनौ मरुतश्रोच शोष्मपाश्च गन्धर्वयक्षासुरसिद्धसंज्ञा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं बहुमहाबाहो बहुबाहुरुपादं बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहम् नभस्पृश्यं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु दंष्टाकरालानि च ते मुखानि दृष्टैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमे च त्वां धृतराष्ट्रस्य पुत्र सर्वे सहैवावनिपालसङ्गे भीष्मो द्रोणासूतपुत्रस्तथासो सहास्मदीयैरपि योधमुखै वक्त्राणि ते त्वरमाणा विशन्ति द्रंष्टाकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दश्यन्ते चूर्णितैरुद्यमांसे आशा माताजी कंटिन्यू यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राणि विज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकान् तवापि वक्त्राणि समृद्धवेगाः लील्यसेग्रसमाना समन्ता लोकान् समग्रान् वदने ज्वलब्धिः तेजोभिरापूर्य जगत् समग्रं वासस्तवोग्रा प्रतपन्ति विष्णु आख्याहि मे को भवनुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे
एव स्थिता प्रत्यनिकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मयेवेति निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यान् अपि योधवीरान् मया हतांस्त्वं जहीम व्यतिष्ठ युध्यस्व जेतासिरणे सपत्नान् संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाय कृष्ण सगद्गदं भीत प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरुज्यते च रक्षांसि भीता दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन नमिरान् महात्मान् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवा पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपं वायुर्यमो अग्निवरुणः शशङ्खाः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथा पृष्ठतस्ते नमोऽस्तु ते सर्व एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे हे सखेति अजानता महिमानातवेदं मया प्रमादात् प्रणयेन वापि यच्छावः सार्थमसत्कृतोऽपि कृतोऽसि विहारशय्यशनभोजनेषु एको तवाप्याच्युत तत्सक्षमक्षं तत्क्षमाये त्वामः पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुगरीयान् न तत्समोऽस्याभ्यधिक कुतोऽन्यो लोकत्रयेऽप्या प्रतिभा प्रभावा तस्मान् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीढ्यं पितेव पुत्रस्य सखेव सख्यु प्रियहरसि देव सोढुम् अदृष्टपूर्वं मृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तमिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शिमात्मा योगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञाध्ययनेर्न दानेर्न च क्रियभिर्न तपोभिरुग्रैः एवं रूपसख्याहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यथा मा च विमूढ भावो दृष्ट्वा रूपं युगोर मिदृङ्मेदं व्यपेत भीमि प्रीतमाना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य पूर्वहात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्ता सचेता प्रकृतिं गता श्रीभगवान् उवाच सुदुर्दुषमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदेन तपसा न दानेन चेज्जया शक्यवेयम् एवं विदो द्रष्टुं
दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरा सर्वभूतेषु यसा मामेति पाण्डव। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप दर्शन योगो नाम एकदशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे राम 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 हरे राम हरे हरे राम हरे राम हरे हरे कृष्ण हरे। इंग्लिश डिपार्टमेंट। अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मयि आवेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धाया परयोपेतास्ते मे युक्ता तमादः। ये ते अक्षरमर्देश्यम् अव्यक्तां पर्युपासते सर्वत्रागम अचिन्त्यं च कुतस्थम् अचलं ध्रुवं सन्नियामेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति माम् एव सर्वभूताहिते रतः। क्लेशो अधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखां देहाद् भवति अवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यासमत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धार्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मयि आवेशितचेतसा। मयि एव मन आतत्स्व मयि बुद्धिं निवेशय निवासिष्यसि मयि एव अत ऊर्ध्वं न संशयः। अत चित्तं समादातुं न नोषि मयि स्थिरम् अभ्यासयोगेन ततो माम् इच्छाप्तुं धनञ्जय। अभ्यासे अपि असमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि। हरे कृष्ण। अतैतदप्यशक्तोऽसि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कार समदुःखसुखक्षमी सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः। हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भः परित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेषि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानोपमानयोः शीतोष्ण दुःख सुखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमथे भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। सर्व हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे। तुलु डिपार्टमेंट। हरे कृष्ण। हरे कृष्ण माताजी हरे कृष्ण। ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञ विभागयोगः। अर्जुन उवाच
प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुम् इच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवान् उवाच इदं शरीर कौन्तेय क्षेत्रम् इत्यभिधीयते एतद् यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतच्चय सचयो यत्प्रभावो च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रापदैः चैव हेतुमद्भिर्विनिश्चितैः। महाभूतानि अहङ्कारो बुद्धिरव्यक्तम् एव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरा इच्छा द्वेषा सुख दुःखं सङ्गाचेतना धृति एतत्क्षेत्रं समासेन सविविकार उदारतम्। अमानित्वम् अदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्यो उपसानं शौचं स्थैर्यम् आत्मा विनिग्रह। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् आसक्तिरनभिष्टाङ्गः पुत्रधारा गृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चान्ययोगेन भक्तिरव्याभिचारिणी विविक्तादेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यदथो अन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतम् अश्नुते अनादिमत्परं ब्रह्म न सत्तन्न सदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षि शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वम् आवृत्य तिष्ठति सर्वेन्द्रिया गुणभासं सर्वेन्द्रिया विवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्त च भूतानाम् अचरं चरमेव च सूक्ष्मात्वात् तदविज्ञेयं दूरस्थं चान्तिके च अविभक्तं च भूतेषु विभक्तामिव च स्थितं भूतभर्तृ च तज्ज्ञेयं प्रशिष्णु प्रभविष्णु च। कंटिन्यू प्रभु। हरे कृष्ण माता। ज्योतिष्यामपि तज्ज्योति तमसा परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासता मद्भक्ता एतद्विज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विद्यानादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्याकारणकर्तृत्वे हेतो प्रकृतिरुच्यते पुरुषा सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषा प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सद् असद्योनिजन्मसु उपदृष्टा अनुमन्ता च भर्ता भोक्ता महेश्वरा परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परा एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मनमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेमवजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणा यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्त्वा विनश्यन्त यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं
न हि हिंस्यात्मनात्मानं ततो याति परमं गतिम् प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः य पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तथा अनादित्वनिर्गुणत्वात् परमात्मा यमव्यया शरीरोऽस्तोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तदात्मानोपलिप्यते यथा प्रकाशयत्येक कृष्णं लोकमिमं रवि क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषः भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्तु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योगो नाम त्रयोदशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे हरे राम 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 हरे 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 राम। हरे कृष्णा अरविंद प्रभु जी हरे कृष्णा। अरविंद प्रभु जी यस 1 सेकंड माता जी। माताजी दिव्या माताजी को पोहोचते थे माताजी स्क्रीन शेयर करिए। हरे कृष्णा अरविंद प्रभु जी। हरे कृष्ण माता हरे कृष्ण। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिम् इतः गता इदं ज्ञानम् उपाश्रित्य मम साधम्य आगत सर्गे अपि न उपजायन्ते प्रलये न व्यथन्ति च मम योनि महद् ब्रह्म तस्मिन् गर्भं ददाम्यहं संभवं सर्वभूतानां ततः भवति भारत सर्वयोनिषु कौन्तेय मूर्तया सम्भवन्ति या तासां ब्रह्म महद्योनि अहं बीजप्रदः पिता सत्त्वरजस्तम इति गुणा प्रकृति संभवान् निबध्नन्ति महाबाहो देहे देहिनम् अव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकम् अनामयं सुखसंगेन बध्नाति ज्ञानसंगेन च नघ रजोरागात्मकं विद्धि तृष्णात् संगं समुद्धवन् तद्निबध्नाति कौन्तेय कर्मसंगेन देहिनं तमस्तु अज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः ततद्निबध्नन्ति भारत सत्वं सुखे संजयते रजः कर्माणि भारत ज्ञानमावृत्य तं तु तमः प्रमादे संजत्युतः रजः तमः च अभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा। हरे कृष्ण। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा रजस्यैतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोहे एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च
प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यन्त्रिन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते। अर्जुन उवाच कैर्लिङ्गेऽस्त्रीन् गुणानेतान् अतितो भवति प्रभो किमाचारः कथयितुं स्त्रीन् गुणान्नतिवर्तते। श्रीभगवानुवाच प्रकाशै च प्रवृत्तै च मोहोमेव च पाण्डव न द्वेष्टि समप्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति निङ्गते समदुःखसुखस्वस्थः समलोष्ठाशमकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतश्च उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। हरे कृष्णा हरे कृष्णा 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 हरे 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 राम चैप्टर 15 इंग्लिश डिपार्टमेंट देविका माताजी। हरे कृष्णा। हरे कृष्ण माताजी। ओम श्री कृष्ण परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तम योगः। श्री भगवान् उवाच ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्चोर्ध्वं च प्रसुप्तस्तस्य शाखा गुणा प्रबुद्धा विषया प्रवालः अधश्च मूल्यान् अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपं सेह ततफलप्यते नान्तो न चान्दिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा तथा परं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्ते निभूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसुता पुराणी निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्जैर्गच्छन्तमूढा पदम् अव्ययं तत् न तद्भासयति सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तेने तद्धाम परमं मम ममैवांशो जीवलोके जीवभूत सनातनः मनुष्यस्थानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदा वाप्नोति यच्चाप्युत्कामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च
रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं व्यापी भुञ्जनं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। हरे कृष्ण। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वस् सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यनं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। कृष्ण कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे राम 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 हरे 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 राम हरे राम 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 हरे हरे राम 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 हरे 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 राम हरे राम हरे कृष्ण। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धे ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् द्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं जाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मनोऽल्पबुद्धयः प्रभवन्त्यग्रकर्माणा क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानं मदान्विताः मोहाद् गृहीत्वा सद्ग्राहान्
प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयं च प्रलयन्ता उपाश्रिताः कामभोगपरमाम् एतावदिति निश्चिताः आशापाशशतैर्बद्धा कामक्रोधापरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थ सञ्चयान्। हरे कृष्णा। इदमत्यमया लब्धं मिमं प्राप्स्ये मनोरथम् इदमस्ति तममभिमे भविष्यन्ति पुनर्धनम् असौ मया हतः शत्रुर्हनिषे चाबरानपि ईशरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्यो अभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यच्चे दास्यामि मोदिष्य इत्यज्ञानविमोहिता अनेकचित्तविभ्रान्ता मोहजालसमावृता प्रसक्ता कामभोगेषु पतन्ति नरकेषु जौ आत्मसम्भाविता स्तब्धा धनमानमदानिधा यजन्ते नाम यज्ञस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिता मामात्मा परदेहेषु प्रत्युषन्दोऽप्यसूयगा तानहं दिशतः क्रूरान् संसारेषु नराधमान् क्षिपाम्य अशुभान् सुरीषेव योनिषु आसुरीयोनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेया ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तदा लोभा तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्त कौन्तेया तमोदारैस्त्रिभिर्नरा आचरत्यात्मना श्रेयस्ततो याति परां गतिम् या शास्त्रविधिमुत्सृज्य वर्तते कामकारता न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ओं तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्बन्धियोगभागयोगो नाम षोडशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्ण कृष्णा हरे कृष्ण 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 हरे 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 राम हरे हरे राम हरे राम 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 हरे हरे राम हरे राम कृष्ण हरे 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 राम राम हरे राम हरे राम राम हरे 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 कृष्ण। ॐ नमो भगवते वासुदेवाय। अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्त शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारमस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिदं शृणु। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारा सात्विकप्रियाः कट्वम्लवणात्युष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं
भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यत्नो विधिद्रष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इज्यते भरतश्रेष्ठा तं यत्नं विद्धि राजसं विधिहीनमसृष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यत्नं तामसं परिचक्षते देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनित्येककरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तपम् उच्यते मनप्रसाद सौम्यत्वं मौनम् आत्मविनिग्रहः भावसंशुद्धिः तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्प्रविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमान पूजार्थं तपोदम्भेन चैव यत् क्रियते तत् इह प्रोक्तं राजसं छलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्य उत्साधनार्थं वा तत्तामसमुदाहृतम् दातव्यं यदि यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत् प्रत्युपकारार्थं फलं मुषिध्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृत अदेशकाले यद्दानम् अपात्रेभ्यः च दीयते असत्कृतम् अवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सत् इति निर्देशो ब्रह्मणा त्रिविधः स्मृतः ब्राह्मणार्थेन वेदाश्च यज्ञाश्च अभिहिता पुरा तस्मादोमिति उदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्यं मनसि सन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सद्विद्ये तत् प्रयुज्यते वसस्ते कर्मणि तदा तत्शब्दं पार्थो उज्यते यज्ञे तपसि दाने च स्थिति तदिति चोच्यते कर्म चैव तदर्थीयं सतीत्येव अभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असत् इत्युच्यते पार्थ न च तत्प्रेत्यनो इह ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभागयोगो नाम 17 हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 राम हरे राम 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 हरे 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 राम हरे कृष्णा चंद्रिका माताजी हरे कृष्ण माताजी स्टार्ट। श्री कृष्ण परब्रह्मणे नमः अष्टादशोऽध्यायः मोक्षसन्न्यासयोगः अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदान तपकर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्त्वा त्यागे भरतसुत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधा सम्प्रकीर्तितः यज्ञदान तपकर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतन्यापि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः
तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्या कुशलं कर्म कुशले नानुषज्यते त्यागी सत्त्व समाविष्टो मेधावी छिन्न संशयः। हरे कृष्ण। ಹತ್ತಾಗಿದೆ ಮಾತಾಜಿ, ಮುಂದೆ ಹೋಗ್ಬೇಕಾ? हरे कृष्ण माताजी, who's name next week? हरे कृष्ण रीना माताजी। हरे कृष्ण माताजी। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सा त्यागित्यभिष्टं मिश्रं त्रिविधं कर्मणः फलं भवत्यात्यागिनां प्रेत्या न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणां करणं च बुद्धं विविधाश्च पृथक् दैवं च विभातपञ्चमं शरीरवाङ्मनोभिर्यत् कर्मा प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्याकृतबुद्धित्वात् नासा पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमां लोकान् नाहन्ति नानिबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोच्यते गुणसाङ्ख्याने यथा वच्छृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। हरे कृष्ण माता। ಹೌದು ಮಾತಾಜಿ। ಗೀತಗಮ್ಯ ಮಾತಾಜಿ। ಹರೇ ಕೃಷ್ಣ। ಗೀತಗಮ್ಯ ಮಾತಾಜಿ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ। हरे कृष्ण माताजी। ओके। पृथक्त्वेना तु यज्ञानं नानाभावान् पृथग्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृष्णावदेकस्मिन् कार्ये सक्तामहैतुकम् अर्थवत् अल्पं चातत् तामसम् उदाहृतम् नियतं संगरहितं रागद्वेषात् कृतम् अपलाप्रेप्सुना कर्म यत्तात् सात्विकमुच्यते यत्तु कामेप्सुना कर्म सा अहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसम् उदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्षा च पौरुषं मोहदारयभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसंगो अनहंवादी धृत्युत्साह समन्वितः सिद्धिसिद्ध्यो निर्विकार कर्ता सात्विक उच्यते रागी कर्मा फलाप्रेप्सुर् लुब्धो हिंसात्मको अशुचिः हर्षशोकान्वित कर्ता राजसा परिकीर्तिता आयुक्ता प्रकृता स्तब्धा शशो नैष्कृति को अलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणस्त्रिविधं शृणु प्रोच्यमाना अशेषेण पृथक्त्वेन धनञ्जय
प्रवृत्तिं च निवृत्तिं च कार्यकार्ये भयाभये बन्धमोक्षं च वेत्ति बुद्धि सा पार्थ सात्विकी। हरे कृष्ण माताजी। नित्यांगी माताजी। हरे कृष्णा। हरे कृष्ण माताजी। ओके। यया धर्मम् अधर्मं च कार्यमेव च अथ अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसा वृत्ता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। तृतीयया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति धर्मेदाः धृतिः सा पार्थ तामसी। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद् रमते मयत्र दुःखान्तं च निगच्छति। यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम्। विषयेन्द्रिय संयोगा तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंश्रुतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोक्तं तत्तामसम् उदाहृतम्। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं तदेभिः स्यात् त्रिभिर्गुणैः। ಮಾತಾಜಿನ ಹೇಳ್ಬೇಕಾ? ಹರೇ ಕೃಷ್ಣ. ಹರೇ ಕೃಷ್ಣ. ಹರಿಣಿ ಕೃಷ್ಣ ಪ್ರಿಯ ಮಾತಾಜಿ. ಹರಿಣಿ ಕೃಷ್ಣ ಪ್ರಿಯ ಮಾತಾಜಿ. ब्रह्मण क्षत्रिय विशां शूद्राणां च परन्तप कर्माणि प्रवियुक्तानि स्वभाव प्रभवैर्गुणै शमोदमस्तपशौचं शान्तिरार्जवम् एव च ज्ञानं विज्ञानम् आस्तिक्यं ब्रह्म कर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे च अपि अपलायनं दानम् ईश्वरभावश्च शास्त्रं स्वभावजं रशिगोरक्ष वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्य अपि स्वभावजं स्वे स्वे कर्मणि अभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्म विगुणः परधर्मात् सुनिश्चितात् स्वभावनियतं कर्म कुर्वन् न आप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषम् अपि न त्यजेत् सर्वारम्भ हि दोषेण धूमेन अग्निरिव आवृताः असक्तबुद्धि सर्वत्र हितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। ಹರೇ ಕೃಷ್ಣ. ಗೌರಿ ಪ್ರಿಯ ಮಾತಾಜಿ ಹ್ಯಾಂಡ್ ರೈಸ್ ಮಾಡಲಿಲ್ಲ. ಗೌರಿ ಪ್ರಿಯ ಮಾತಾಜಿ. ಓಕೆ. ರೂಪಶಂಕರ್ ಮಾತಾಜಿ. ಹರೇ ಕೃಷ್ಣ. ರೂಪಶಂಕರ್ ಮಾತಾಜಿ. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಹರೇ ಕೃಷ್ಣ. ಓಕೆ. या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् त्यक्त्वा रागद्वेषौ विदस्य च विविक्तसेवी लघ्वाशी यतवा कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममा शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्
सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादाद्वाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भवा मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अत चेत्त्वमहङ्कारात् न श्रोष्यसि विनक्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्येष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् हरे कृष्ण धन्यवाद हरे कृष्ण उमा कुलकर्णी माताजी हरे कृष्ण उमा कुलकर्णी माताजी उत्तम पद्मदेवी माताजी ಹೇಳಿ ಮಾತಾಜಿ हरे कृष्ण माताजी हरे कृष्ण ईश्वर सर्वभूतानां उद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्ररूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद्-गुह्यतरं मया विमृशैत तदशेषेण एतेच्छसि तथा कुरु सर्वगुह्यतमं भूया शृणु मे परमं वचः इष्टो असि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं तं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां यो अभ्यसूयति या इमं परमं गुह्यं मद्वेष्वाभिधास्यति भक्तिं मयि परां कृत्वा मामे वैशत्य संशयः न च तस्मान् मनुष्येषु कच्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्य प्रियतरो भुवि अद्देशते छया इमं धर्मं संवादमाययो ज्ञानयज्ञेन तेनाहम् इष्टस्यामति मे मतिः हरे कृष्ण माताजी हरे कृष्ण शांति रूपिणी माताजी हरे कृष्ण हरे कृष्ण शांति रूपिणी माताजी हरे कृष्ण शकुंतला माताजी हरे कृष्ण ಹರೇ ಕೃಷ್ಣ ಅನ್ಮ್ಯೂಟ್ ಆಗ್ಲಿಲ್ಲ ಮಾತಾಜಿ ಹರೇ ಕೃಷ್ಣ ಶ್ರದ್ಧವಾನನು ಸೂಯಶ್ಚ ಶೃಣುಯಾತಪಿ ಯೋ ನರಃ ಸೋಪಿ ಮುಕ್ತ ಶುಭಾನ್ ಲೋಕಾನ್ ಪ್ರಾಪ್ನುಯಾತ್ ಪುಣ್ಯಕರ್ಮಣ कश्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चित् ज्ञानमोह प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टमोहः स्मृतिर्लब्ध तत्प्रसादात्मन्मयच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्येहं वासुदेवस्य पार्थस्य च महात्मनः संवादममिं श्रोषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतत् गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयता स्वयं राजन् संस्कृत्य संवादामिमम् अद्भुतं केशवार्जुनयो पुण्यं शिष्यामि च मुहुर्मुहुः तच्च संस्कृत्य रोमम् अत्यद्भुतं हरे विस्मयो मे महान् राजन् शिष्यामि च पुनः पुनः यत्र योगेश्वरो कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूति ध्रुवानीतिमतिर्मम यत्र योगेश्वरो कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूति ध्रुवानीतिमतिर्मम हरे कृष्ण
कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण हरे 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 राम हरे राम हरे राम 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 हरे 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 कृष्णा हरे Hare कृष्णा Krishna, हरे Hare कृष्णा Krishna, कृष्णा Hare कृष्णा Rama, हरे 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 राम हरे राम हरे हरे राम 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 हरे हरे Hare हरे Krishna, कृष्णा Krishna हरे Krishna, कृष्णा Hare हरे Rama, राम Hare राम Rama, हरे Hare Rama, हरे राम Rama राम Rama, हरे Hare हरे Hare, हरे Rama Hare हरे Rama, कृष्णा Krishna कृष्णा Krishna, Hare कृष्णा Hare, हरे हरे Rama Joining Hare Krishna. So please take darshan of Shri Shri Radha Govinda now. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. So we offer all Hare this Krishna, Hare 700 Krishna. slokas. We offer all the 700 slokas to the lotus feet of Sri Sri Radha Govinda for the pleasure of Sri Sri Gauranitai and Srila Prabhupada. Also, we pray to Bhagavad Gita to give her mercy. Okay, devotees have made nice chariot where the horses are there, and there is the chariot with Bhagavad Gita. Okay, so hope we all get the blessings. Thank you all for joining. Thank you, language leaders, for your time and patience. And we have some of them have requested to chant, but we have already decided you can all do the chanting in the next sloka recitation. This is exclusively only for the preachers of online Bhagavad Gita sessions. We pray to Sri Sri Radha Govinda to bless all the devotees who have joined. There's some problem with the temple camera. So that's why I'm going on the phone. Hare Krishna. I'll give you a close darshan. Hare Krishna, Krishna Krishna, Hare Hare, हरे हरे राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 Hare कृष्णा Krishna, कृष्णा Krishna कृष्णा Krishna, Hare कृष्णा Hare, Hare हरे Rama, हरे Ram हरे Ram, राम हरे राम Rama Hare राम Rama, राम हरे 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 Hare हरे Ram, Hare Rama, Ram Ram, हरे कृष्णा हरे हरे Rama Rama, Hare Hare Hare, Rama, Rama राम Rama, Hare राम Krishna, Hare राम Hare, राम Krishna हरे Krishna, Hare हरे Rama, Krishna Rama Hare Rama, Rama, Hare Rama कृष्णा Krishna, Rama, Hare कृष्णा Hare, हरे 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 कृष्णा हरे हरे Krishna Krishna, हरे Hare राम Hare, हरे Rama हरे Hare Rama, Rama हरे कृष्णा Rama, हरे Hare हरे Hare, हरे राम राम Krishna राम Krishna, हरे हरे Rama Hare कृष्णा Rama, हरे Rama Rama, Hare Hare. Thank you all for joining. Hare Krishna. Hare Krishna. Thank you all for joining. Panjakalpadrubhasya, Kripa Siddhi Devacha, Patitana Pavane Vaishnavi. Kodi Vaishnavi ki jai. Hare Krishna, everyone. Hare Krishna, Hare Krishna. थैंक यू थैंक यू माता माता जी जी हरे हरे कृष्णा जय Thank प्रणाम you. हरे कृष्णा Hare Krishna, Hare Krishna. Hare Krishna, Krishna, Hare Hare Krishna Krishna. Mataji. Krishna Mataji, please send that chariot photo. Hare Please Krishna send Mataji. chariot Hare photo. Krishna Mataji. Hare Krishna Hare Mataji. Krishna Mataji, please send Hare chariot Krishna, photo. Mataji. Yes, yes, yes. धन्यवाद Hare Krishna. Thank you. Hare Krishna Mataji.